संयुक्तं वनिना ज्योतितं प्रियं गृहानमङ्गलं दीपं त्रैलोक्यतिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्रायमाकर्कात्कोरा दिव्यज्योतिर्नमोऽस्तुते श्रीमहासरस्वतये नमः श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् देवीं देवाः स्वां विश्वरूपा पशवो वदन्ति स्थानामन्त्रेषु मूर्जन्दुहाना धेनुर्वागस्मानवसिष्ठुलयितो अयं मुहूर्तः सुमुहूर्तो अस्तु शुभमस्तु अस्य सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां मच्चन्दानुकूल्यता फलसिद्धिरस्तु ईश्वरनामरूपाभ्यां या देवी सर्वमङ्गलां तयोः संस्मरणातुं सां सर्वतो जयमङ्गलं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुधिरं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेन दीर्घं स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूति ध्रुवानेतरमतरं मम स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलाम् तेषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः तेषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्या नमः उमामहेश्वराभ्या नमः वाणी हिरण्यगर्भाभ्या नमः शचीपुरन्दराभ्या नमः अरुन्धती वसिष्ठाभ्या नमः श्री सीतारामाभ्यो नमः माता पितृभ्यो नमः।